द्वादशस्कन्धः अथैकादशोऽध्यायः 11th chapter from sloka 27. शौनक उवाच शुको यदाह भगवान् विष्णुराताय शृण्वते शुको यदाह भगवान् विष्णुराताय शृण्वते सौरो गणो मासि मासि नानावसति सप्तकः सौरो गणो मासि मासि नानावसति सप्तकः सौरो गणो मासि मासि नानावसति सप्तकः शुको यदाह भगवान् विष्णुराताय शृण्वते सौरो गणो मासि मासि नानावसति सप्तकः तेषां नामानि कर्माणि संयुक्तानाम् अधीश्वरैः तेषां नामानि कर्माणि संयुक्तानाम् अधीश्वरैः तेषां नामानि कर्माणि संयुक्तानाम् अधीश्वरैः ब्रूहि न श्रद्धधानानां व्यूहं सूर्यात्मनो हरेः तेषां नामानि कर्माणि संयुक्तानाम् अधीश्वरैः ब्रूहि न श्रद्धधानानां व्यूहं सूर्यात्मनो हरेः सूत उवाच अनाद्य विद्यया विष्णोः आत्मनः सर्वदेहिनाम् अनाद्यविद्यया विष्णोः आत्मनः सर्वदेहिनाम् अनाद्यविद्यया विष्णोः आत्मनः सर्वदेहिनाम् निर्मितो लोकतन्त्रोऽयं लोकेषु परिवर्तते निर्मितो लोकतन्त्रोऽयं लोकेषु परिवर्तते निर्मितो लोकतन्त्रोऽयं लोकेषु परिवर्तते सुत उवाच अनाद्यविद्यया विष्णोः आत्मनः सर्वदेहिनाम् निर्मितो लोकतन्त्रोऽयं लोकेषु परिवर्तते एक एव हि लोकानां सूर्य आत्मा आदिकृद्धरिः एक एव हि लोकानां सूर्य आत्मा आदिकृद्धरिः एक एव हि लोकानां सूर्य आत्मा आदिकृद्धरिः सर्ववेदक्रियामूलं ऋषिभिः बहुधोदितः सर्ववेदक्रियामूलं ऋषिभिः बहुधोदितः सर्ववेदक्रियामूलं ऋषिभिः बहुधोदितः एक एव हि लोकानां सूर्य आत्मा आदिकृद्धरिः सर्ववेदक्रियामूलं ऋषिभिः बहुधोदितः कालो देशक्रिया कर्ता करणं कार्यमागमः कालो देशक्रिया कर्ता करणं कार्यमागमः कालो देशक्रिया कर्ता करणं कार्यमागमः द्रव्यं फलमिति ब्रह्मण्णवधुक्तो जया हरिः द्रव्यं फलमिति ब्रह्मण्णवधुक्तो जया हरिः द्रव्यं फलमिति ब्रह्मण्णवधुक्तो जया हरिः कालो देशक्रिया कर्ता करणं कार्यमागमः द्रव्यं फलमिति ब्रह्मण्णवधुक्तो जया हरिः मध्वादिषु द्वादशसु भगवान् कालरूपधृक् मध्वादिषु द्वादशसु भगवान् कालरूपधृक् मध्वादिषु द्वादशसु भगवान् कालरूपधृक्
लोकतन्त्राय चरति पृथक् द्वादश बिल्गणैः लोकतन्त्राय चरति पृथक् द्वादश बिल्गणैः मध्वादशसु भगवान् कालरूपधृक् लोकतन्त्राय चरति पृथक् द्वादश बिल्गणैः धाता कृतस्थली हेतिः वासुकी रथ कृन्मुने आकाशस्थले हेतिः वासुकी रथ कृन्मुने आकाशस्थले हेतिः वासुकी रथ कृन्मुने पुलस्त्यः तुम्बुरुरिति मधुमासं नयन्त्यमी पुलस्त्यः तुम्बुरुरिति मधुमासं नयन्त्यमी काकाकृतस्थले हेतिः वासुकी रथ कृन्मुने पुलस्त्यः तुम्बुरुरिति मधुमासं नयन्त्यमी अर्यमा पुलहोथौजा प्रहेतिः पुञ्जिकस्थली नारदः कच्छनीरश्च नयन्त्येते स्म माधवम् नारदः कच्छनीरश्च नयन्त्येते स्म माधवम् नारदः कच्छनीरश्च नयन्त्येते स्म माधवम् अर्यमा पुलहोथौजाः प्रहेतिः पुञ्जिकस्थले नारदः कच्छनीरश्च नयन्त्येते स्म माधवम् मित्रोत्रिः पौरुषेयो तदक्षको मेनकाः पौरुषेयो मेनकाः मित्रोत्रिपौरुषेयो तदक्षको मेनकाः रतस्वन इति ह्येते शुक्रमासं नयन्त्यमी वसिष्ठो वरुणो रम्भा सहजन्यस्तथा उहुः शुक्रः चित्रस्वनश्चैव शुचिमासं नयन्त्यमी इन्द्रो विश्वावसुश्रोता एलापत्रस्तताङ्गिराः इन्द्रो विश्वावसुश्रोता प्रम्लोचा राक्षसो वर्यः नभो मासं नयन्त्यमी राक्षसो नभो मासं नयन्त्यमी प्रम्लोचा राक्षसो वर्यः नभो मासं नयन्त्यमी इन्द्रो विश्वावसुश्रोता एलापत्रस्तथाङ्गिराः प्रम्लोचा राक्षसो वर्यः नभो मासं नयन्त्यमी विवस्व अनुग्रसेनश्च व्याघ्र आसारणो भृगुः अनुम्लोचा शङ्खपालो नभस्याख्यं नयन्त्यमी शङ्खपालो नभस्याख्यं नयन्त्यमी
नयन्त्यमे विवस्वाग्रसेनश्च व्याघ्रासारणो भृगुः अनुलोचा शङ्खपालो नमस्याख्यं नयन्त्यमे पूषा धनञ्जयो वातः सुषेणः सुरुचिस्तथा धनञ्जयो वातः सुषेणः सुरुचिस्तथा पूषा धनञ्जयो वातः सुषेणः सुरुचिस्तथा घृताची गौतमश्चेति तपोमासं नयन्त्यमी गौतमश्चेति तपोमासं नयन्त्यमे घृताची गौतमश्चेति तपोमासं नयन्त्यमे पूषा धनञ्जयो वातः सुषेणः सुरुचिस्तथा घृताची गौतमश्चेति तपोमासं नयन्त्यमे क्रतुर्वर्चा भरद्वाजः पर्जन्यस्येन जित्तथा भरद्वाजः पर्जन्यस्येन जित्तथा भरद्वाजः पर्जन्यस्येन जित्तथा विश्व ऐरावतश्चैव तपस्याख्यं नयन्त्यमी ऐरावतश्चैव तपस्याख्यं नयन्त्यमे विश्वैरावतश्चैव तपस्याख्यं नयन्त्यमे क्रतुर्वर्चा भरद्वाजः पर्जन्यस्येन जित्तथा विश्वैरावतश्चैव तपस्याख्यं नयन्त्यमे अतांशुः कश्यपस्तार्क्ष्य ऋतसेनस्तथोर्वशी विद्युच्छत्रुर्महाशङ्कः सहोमासं नयन्त्यमी विद्युच्छत्रमहाशङ्कः सहोमासं नयन्त्यमे कश्यपस्तार्क्ष्यर्दसेनस्तथोर्वशी विद्युच्छत्रमहाशङ्कः सहोमासं नयन्त्यमे भगस्फूर्जोरिष्टने भगस्फूर्जः अरिष्टनेमिरूर्णम् आयुश्च पञ्चमः कर्कोटकः पूर्वचित्तिः पुष्यमासं नयन्त्यमी त्वष्टाऋषिकतनयः कम्बलश्च तिलोत्तमा ब्रह्मापेतोत शतजित् धृतराष्ट्र इशम्बराः विष्णुः अश्वतरो रम्भा सूर्यवर्चाश्च सत्यजित् विश्वामित्रो मखापेत ऊर्जमासं नयन्त्यमी विश्वामित्रो मखापेत ऊर्जमासं नयन्त्यमी विष्णुः एता भगवतो विष्णोः आदित्यस्य विभूतयः
मरतां सन्ध्ययो नृणां हरन्त्यं हो दिने दिने द्वादशस्वपि मासेषु देवोऽसौ षड्भिरस्य वै शरन् समन्तात्तनुते परत्रेह च सन्मतिम् सामग्र्यजुर्भिस्तलिङ्गैः ऋषयः संस्तुवन्त्यवुम् सामऋग्यजुर्भिः तल्लिङ्गैः ऋषयः संस्तुवन्त्यवुम् सामऋग्यजुर्भिः तल्लिङ्गैः ऋषयः संस्तुवन्त्यमुम् गन्धर्वास्तं प्रगायन्ति नृत्यन्ति अप्सरसो ग्रतः सामरज्यजुर्भिः तल्लिङ्गैः गन्धर्वास्तं प्रगायन्ते नृत्यन्ति अप्सरसो ग्रतः उन्नह्यन्ति रथं नागाः ग्रामण्यो रथयोजकाः चोदयन्ति रथं पृष्ठे नैऋता बलशालिनः वालकिल्या सहस्राणि षष्टिर्ब्रह्मर्षयो मलाः पुरतः अभिमुखं यान्ति स्तुवन्ति स्तुतिभिर्विभुम् एवं हि अनादिनिधनः भगवान् हरिरीश्वरः कल्पे कल्पे स्वमात्मानं व्यूह्य लोकानवत्यजः कल्पे कल्पे स्वमात्मानं व्यूह्य लोकानवत्यजः
श्रीमद् भागवते